शस्त्र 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 अस्त्रम् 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 शात्रवाणाम् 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 शलभकुलम् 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 इव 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 ज्वालया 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 लेलिहाना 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 घोषैः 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 स्वैः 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 क्षोभयन्ती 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 विघटित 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 भगवत् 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 योगनिद्रान् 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 समुद्रान् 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 व्यूढ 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 उरः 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 प्रौढचार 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 त्रुटित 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 पटुरटत् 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 कीकस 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 क्षुण्णदैत्या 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 नेमिः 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 सौदर्शनी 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 वह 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 श्रियम् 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 अतिशयिनीम् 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 दाशतात् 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 आशताब्दम् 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 शस्त्रास्त्रम् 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 शात्रवाणाम् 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 शलभकुलमिव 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 ज्वालया लेलिहाना ज्वालया लेलिहाना ज्वालया लेलिहाना घोषैः स्वैः घोषैः स्वैः घोषैः स्वैः क्षोभयन्ती शोभयन्ती शोभयन्ती विघटित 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 भगवद्योगनिद्रान् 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 समुद्रान् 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 व्यूढोरः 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 प्रौढचार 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 त्रुटित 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 पटुरटत् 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 कीकसक्षुण्णदैत्या कीकस क्षुण्णदैत्या कीकस क्षुण्णदैत्या नेमिः सौदर्शनीवः नेमिः सौदर्शनीवः नेमिः सौदर्शनीवः श्रियमतिशयिनीम् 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 दाशतादाशताब्दम् दाशता दाशताब्दम् दाशता दाशताब्दम् शस्त्रास्त्रम् शात्रवाणाम् शलभकुलमिव ज्वालया लेलिहाना शस्त्रास्त्रम् शात्रवाणाम् शलभकुलमिव ज्वालया लेलिहाना शस्त्रास्त्रम् शात्रवाणाम् शलभकुलमिव ज्वालया लेलिहाना
घोषैस्वैः क्षोभयन्ती विघटितभगवद्योगनिद्रान् समुद्रान् घोषैस्वैक्षोभयन्ती विघटित भगवद्योग निद्रान् समुद्रान् घोषैस्वैक्षोभयन्ती विघटित भगवद्योग निद्रान् समुद्रान् यूढोरः प्रौढचारत्रुटित पटुरटत्कीकसक्षुण्णदैत्या यूढोर प्रौढचार त्रुटित पटरटत्कीकसक्षुन्न दैत्या यूढोर प्रौढचार त्रुटित पटुरटत्कीकसक्षुन्न दैत्या नेमिः सौदर्शनीवः श्रियमतिशयिनीं दाशता दाशताब्दम् नेमिः सौदर्शनीवः श्रियमतिशयिनीं दाशता दाशताब्दम् नेमिः सौदर्शनीवः श्रियमतिशयिनीं दाशता दाशताब्दम् शस्त्रास्त्रं शास्त्रवाणां शलभकुलमिव ज्वालया लेलिहाना घोषैस्वैक्षोभयन्ती विघटितभगवद्योगनिद्रान् समुद्रान् यूढोरः प्रौढचारत्रुटित पटुरटत्कीकसक्षुण्णदैत्या नेमिः सौदर्शनीवः श्रियमतिशयिनीं दाशता दाशताब्दम्